इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्य वार्ताः। क्षम्यताम्, वार्ताः विस्तरेण। एससीओ संस्थायाः विदेशमन्त्रिणां द्विदिवसीय समागमः ह्यस्तनात् गोवानगरे आरभ्यते। विदेशमन्त्री एस जयशंकरः एससीओ महासचिवेन झांग मिंग इत्यनेन सह वार्ताम् अकरोत्। शंघाई कोऑपरेशन ऑर्गेनाइजेशन एससीओ इत्युक्ते शंघाई समूहीकरण सदस्यभूतानां विदेशमन्त्रिणां सभायाः कृते गोवानगरं प्रति प्रायशः जनानाम् आगमनं समारब्धम्। रूसस्य विदेशमन्त्री सर्गेई लावरोवः गोवानगरे ह्यः एव अवतरितः अस्ति। ह्यः प्रातः विदेशमन्त्री डॉ एस जयशंकरः एससीओ इत्यस्य महासचिवेन झांग मिंग इत्यनेन सह उपवेशनं कृतवान्। डॉ जयशंकरः भारतस्य एससीओ इत्यस्य अध्यक्षतायै समर्थनस्य कृते तस्य प्रशंसाम् अकरोत्। भारतीय पक्षतः एससीओ इत्यस्य अध्यक्षतां प्रति स्वकीयां प्रतिबद्धतां च प्रकटितवान्। सः नवोद्योगस्य पारम्परिक चिकित्सायाः युव सशक्तिकरणस्य बौद्धिकस्थातुः विज्ञान प्रौद्योगिक्योश्च प्रमुख केन्द्रीकरण क्षेत्राणि निर्धारितवान्। गोवानगरे गुरुवासर शुक्रवासरयोः एससीओ इत्यस्य समागमः भवति। पाकिस्तानस्य विदेशमन्त्री बिलावल भुट्टो जरदारी सहितः सीएफएम सदस्याः द्विदिवसीय समागमाय गोवानगरम् आगताः सन्ति। एससीओ इत्यस्य सदस्यराष्ट्राणि सन्ति भारतम्, चीनम्, कजाकिस्तानम्, किर्गिस्तानम्, रूसम्, पाकिस्तानम्, तजाकिस्तानम्, उज्बेकिस्तानम् चेति। शंघाई सहकार संघटनम् एससीओ अष्टसदस्यात्मिका बहुपक्षीया संस्था अस्ति, यस्याः स्थापना एकोत्तर द्विसहस्रतमवर्षस्य जून मासस्य पञ्चदशे दिनांके शंघाई नगरे जाता आसीत्। पाकिस्तान देशस्य कुर्रम जनपदे न्यूनातिन्यूनम् अष्ट जनाः, येष् विद्यालयस्य शिक्षकाः कर्मचारिणश्च सन्ति, गोलिकाघातैः मारिताः। अद्य अशेषे हि विश्वे बुद्ध पूर्णिमा इति पर्व आमान्यते। राष्ट्रपति द्रौपदी मुर्मुः अपि, उपराष्ट्रपतिः जगदीप धनखड़श्च बुद्ध पूर्णिमायाः अवसरे सम्पूर्णे विश्वे स्थितेभ्यः जनेभ्यः भगवतः बुद्धस्य अनुयायिभ्यश्च शुभकामनाः समर्पितवन्तौ। अवसरेऽस्मिन् स्वसन्देशे राष्ट्रपतिः समुदीरितवती यत् करुणायाः प्रतिरूपः भगवान् बुद्धः अस्मभ्यं ज्ञानस्य, सहिष्णुतायाः, सद्गुणस्य च मार्गं प्रदर्शितवान्। संस्कृति मन्त्रालयः, अन्ताराष्ट्रिय बौद्ध संघश्च अद्य नवदिल्ल्यां राष्ट्रिय संग्रहालये वैशाख पूर्णिमाम् आचरति। बिहार प्रदेशे बुद्ध पूर्णिमा पर्व महत् धार्मिक तथा हर्षोल्लासेन च आमान्यते। मुख्यः समारोहः बोध गया नगरस्य समाबोधि मन्दिरे समायोज्यते, यत्र भगवान् बुद्धः पवित्र बोधि वृक्षस्य अधः निर्वाणम् अवाप। लखनऊ नगरस्य इंदिरा गांधी प्रतिष्ठाने अद्य प्रातः खेलो इंडिया विश्वविद्यालय क्रीडा द्वाविंशत्युत्तर द्विसहस्रम् इत्यस्य ध्येयवाक्यं, परिधानस्य, शुभंकरस्य, ज्वालायाः, गीतस्य च केन्द्रीय युव विभाग मन्त्री अनुराग ठाकुरः विमोचनं करिष्यति। खेलो इंडिया विश्वविद्यालय क्रीडायाः तृतीय संस्करणस्य आयोजनं मासस्य त्रयोविंशतितः जून मासस्य तृतीय दिनांक पर्यन्तं भविष्यति। उद्घाटन समारोहः मे मासस्य पञ्चविंशति दिनांके लखनऊ नगरस्य बाबू बनारसीदास विश्वविद्यालये निर्धारितः अस्ति। विमोचन समारोहे उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अपि उपस्थितः भविष्यति। गृहमन्त्री अमितशाह मणिपुरस्य स्थितिं निकषा निरीक्षते, सश्च राज्यस्य, केन्द्रस्य च शीर्षोत्तरदायिभिः अधिकारिभिः सह निरन्तरं सम्पर्कं कुर्वन् अस्ति। आईपीएल इति क्रिकेट क्रीडायां कोलकाता नाइट राइडर्स समूहः अद्य रात्रौ हैदराबाद नगरे सनराइजर हैदराबाद दलं पञ्चधावनांकैः पराजितवान्। क्षम्यतां, ह्यः रात्रौ प्रथमं क्रीडता निर्धारित विंशतिः कन्दुक क्षेपण चक्रेष् नव क्रीडकानां हानौ आहत्य एकसप्तत्योत्तरैकशतं धावनांकाः विजेतृदलेन रचिताः। लक्ष्यम् अनुसरन् हैदराबादः अष्टक्रीडकानां हानौ केवलं षट्षष्ट्योत्तरैकशत धावनांकान्येव अकरोत्। इति वार्ताः।